शिवरक्षास्तोत्र ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य यज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुच्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगाः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायाकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधरः शिरः पातु भालमर्धेन्दुशेखरः नयने वंदनध्वसी कर्ण सर्प विभूषण घाण पा पातु पा जगत्पति जिंहां वागीशर पा कंधरा क्षिकंधर श्रीकंड पा कंठ स्कंधौ विश्वधुरंधर भुजौ भूभार संहार्ता करौ पातु पिनाकधृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटीव्याघ्रज्जिनां परः सन्थिरी पातु दीनार्त शरणागतवत्सलः उरु पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वाङ्गादिसदाशिवः एतां शिवबलोपेतां रक्षां यः पठे। स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुया गृहभूतपिशा चाश्चात् या स्त्रैलोक्ये विचरन्ति ये दूरादाशु पलायन्ते शिवनामभिरक्षणा अभयङ्करनामेदं कवचं पार्वतीपतेः भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिश प्रातुरुध्याय योगीन्द्रो यज्ञवल्क्यस्तथा लिख इति श्रीशिवरक्षास्तोत्रं सम्पूर्णम्